ओ नमः हरिः ओम। न तामिनन्ति मागिनः न धीराः व्रता देवानां प्रथमा ध्रुवाणि न रोदसी इति अद्रुहा वेद्याभिः न पर्वता न मे स्थिवांसः षट् भारान् एकाः अचारन् बिभर्ति ऋतं वरशिष्ठम् उपगावाः आ अगुः तिस्रः महीः उपाराः तस्थुः अत्याः गुहाः द्वे इति निहीते दर्शी एकाः त्रिपाजस्यः वृषभः विश्वरूपः उत त्रिउधा पुरुधा प्रजावान् त्रि अनेकः पत्यते माहीनवान् सह रेतः धाः वृषभः शश्वातीनाम् अभिके आसां पदवीः अबोधि आदित्यानाम् अह्वे चारो नाम आपाः चित् अस्मै अरमन्त देवीः पृथक् व्रजन्तीः परिसि धवः त्रिः कवीनाम् उत त्रिमाता विदथेषु सम्राट् ऋतवारीः योषाणाः तिस्रः अप्याः त्रिः दिवः विदथे पत्यामानाः त्रिः दिवः सवितः वार्याणि दिवे दिवे आसुव त्रिः नः अह्नः त्रिधातु रायः आसुव वसूनि भगात्रातः दिशणे सातगे धाः सविता सोऽसवीति आपाः चित् अस्य रोदासी इति चित् उर्वी इति रत्नं भिक्षन्त सवितुः सवाय त्रिः उत तमादुः नशः रोचनानि त्रिगाः राजन्ति असुरस्य वीराः ऋतवानः शिराः दभासः सन्तो देवाः प्रमे विविक्पान् अविदित् मनीषां धेनुं चरं तें प्रयोताम् अगोपां सद्यः चित् या दुदुहे भूरि धासेः इन्द्राः तत् अग्निः फलिताराः अस्याः इन्द्राः सुपूषा प्रषाणा सुहस्ता दिवः न प्रीताः शशयं दुदुक्रे विश्वे इत अस्यां ऋणयन्त देवाः प्रभः अत्र वसवः सुम्नम् अस्यां याः जामगाः प्रश्ने इच्छन्ति शक्तिं नमस्यन्ति जानते गर्भम् अस्मिन् अच्छा पुत्रं धेनवाः भावशानाः महः चरन्ति बिभ्रातं बभूंषि अच्छा विवक्मि रोदासी इति सुमेके ग्राव्णाः युजानः अध्वरे मनीषा इमाः उङ्गिति ते मनावे भूरिवाराः ऊर्ध्वाः भवन्ति दर्शताः यजत्राः या ते जिह्वा मधुमती मेधाः अग्ने देवेषु उच्यते रुचि तया इह विश्वान् अवासे यजत्रान् आसादग पाजया च मधूनि या ते अग्ने पर्वतस्य इव धारा असश्चन्ति पीपिगात् देवचित्रा ताम् अस्मभ्यं प्रामातिं जाता वेदः वसो इति रास्वा सुमतिं विश्वजन्यां धेनुः प्रत्नस्य काम्यं दुहाना अन्तरिति पुत्रः चरति दक्षिणायाः आद्योतनिं वहति शुभ्रयामा उषसः स्तोमाः अश्विनौ अजीगरिति सुयुक् वहन्ति प्रति वां कृतेन ऊर्ध्वाः भवन्ति पितरा इव मेधाः जरेथाम् अस्मत् विपणेः मनीषां युवोः अवाह चक्रम आयातम् अर्वाक् सुयुग्भिः अश्वैः आमन्येथाम् आगतं कथचित् एवैः विश्वे जनाः सह अश्विनः हवन्ते इमाः हि वां गोर्जिका मधूनि प्रमित्रासः न ददुः उस्रः अग्रे तिरः पुरोचित अश्विनः रजांसि आङ्गुषः वां मघवानः जनेषु पुराणम् ओकाः सख्यं शिवं वां युवोः नरः द्रवीणं जह्नाव्यां पुनरिति कण्वानाः सख्या शिवानि मध्वा मध्येम सह नु समानाः अश्वेना भागिनः इवं दक्षा निगुद्भिः च स जोषासा युवानाः नासत्या तिरः अन्यं दुषाणा सोमं पिबतम् अस्रिधा सुदानु इति सुदानु अश्वेना परि वां इषाः पुरुचिः ईयुः गिभिः एतामानाः अमृद्राः रथाः वां मृतजाः अद्रे ज्योतः परि द्यावा पृथिवी इति याते सद्यः अश्वेना मधुसुत तामः युवाकोः सोमाः तं पातम् आगतं दुरोणे
भूरि वर्पाः करिकृत सुतवातः निःकृतम् आगामिष्ठः मित्रः जनान् यातयति ब्रुवाणः मित्रः दाधार पृथिवीम् उत द्यां मित्रः कृष्टीः अनिमिषा अभिचिष्टे मित्राय हव्यं घृतवाद जुहोत प्र सह मित्र मृताः अस्तु प्रगस्वान् यः ते आदित्य शिक्षाति प्रतेन न हन्यते न जीयते त्वा ऊतः न येनम् अंहाः अश्नोति अन्तीतः न दूराद् अनमीवासाः इळाया मदन्तः मिता अज्ञावः परिमन् आपृथिव्याः आदित्यस्य व्रतम् उपाक्षिगन्ताः पयं मित्रस्य मतौ स्याम अयं मित्रः नमस्याः सुक्षेवाः राजा सुक्षत्रः अजनिष्ठ वेदाः महान् आदित्यः नमासा उपसद्यः यातयद् जानः गृणते सुक्षेवाः तस्मै एतत् पन्यतमाय जुष्टम् अग्नौ मित्राय हविः आजुहोत मित्रस्य चर्षणे धृताः अवाह देवस्य सानसि द्युम्नं चित्रश्रावः तमम् अभि यः महीना दिवं मित्रः बभूव स प्रथाः अभिश्रवाभिः पृथिवीं मित्राय पञ्च येमिरे जनाः अभिष्टशवसे सः देवान् विश्वान् बिभर्ति मित्रः देवेषु आयुषो जनाय वृत्तबर्हिषे इषाः इष्टव्राताः अकरित्याकः इह वः मनासा बन्धुता नरः उषिजाः जग्मुः अभीतानि वेदासा याभिः मायाभिः प्रतिज्योतिपर्वसः सौधन्वनाः यज्ञियं भागम् आनश याभिः शुचिभिः चमसान् अभिंशत यया धिया गाम् अरीणीत चरमाणः तेन हरि इति मनसा निः अतक्षत तेन देव तं विभवः सम् आनश इन्द्रस्य सख्यं विभवः सम् आनशोः मनोः नपातः अपसाः दधन्विरे सौधन्वनासाः अमृत तम् आ ईरिरे विष्ट्वी शमीभिः सुकृताः सुकृत्यजा इन्द्रेण याथ प्रथम सुते स च अथो इति वशानां भवत सह श्रिया न वः प्रतिमे सुकृतानि वागतः सौधन्वनाः ऋभवः वीर्याणि च इन्द्र ऋभुभिः वाजावत्भिः समुक्षितं सुतं सोमम् आवृषस्व गभस्त्योः धिया इषितः मघवन् दाशुषाः गृहे सौधन्वनेभिः सह मत्स्वान्द्रभिः इन्द्र ऋभुमान् वाजवान् मत्स्व इह नः अस्मिन् सवने शच्या पुरस्तुता इमानि तुभ्यं सुसाराणि येमिरे वृता देवानां मनोषः च धर्मभिः इन्द्र ऋभुभिः वाजिभिः वाजयन् इह स्तमं दरितुः उपयाहि यज्ञियं शतं केतेभिः इशिरेभिः आयवे सहस्रनीथः धरस्य होमानि उषाः वाजेन वाजिनी प्रचेताः स्तमं दृशस्व गृणतः मघोनि पुराणी देवी युवतिः पुरं धिः अनुव्रतं चरसे विश्ववारे उषाः देवी अमर्त्या विभाहि चन्द्रराथा सुन्दरताः ईरयन्ति आ त्वा वहन्तु यमासः अश्वाः हिरण्यवर्णां पृथपाजासः ये उषाः प्रतीचि भुवनानि विश्वा ऊर्ध्वा तिष्ठसि अमृतस्य केतुः समानम् अर्थं चरणीयमाना चक्रम् इव नव्यसि आववृत्स्व अव स्युम इव चिन्वति मघोनी उषाः याति सुसारस्य पत्नी स्वः जन्मन्ते स्वभगा दंसाः आ अन्तात् दिवः प्रथे आ पृथिव्याः अच्छा वः देवी उषसं भाति प्रवः भरद्धं नमासा सुवृत्तिम् ऊर्ध्वं मधुधा दिवि पाजाः अश्रेत् प्ररोचना रुरुचे कण्वसन्द्रग ऋतवारी दिवः अर्कैः अबोधि आ रेवती रोदासी इति चित्रं स्थात् आ यतीम् अग्ने उषसं भातीं वामं येषि द्रवेणं भिक्षामाणः ऋतस्य बुध्ने उषसां ईषण्यं वृषा मही इति रोदासी इति आविवेश मही मित्रस्य वरुणस्य माया चन्द्रा इव भानुं विदुधे पुरोत्रा इमाः उङ्गिति वां भ्रमयाः मन्यमानाः युवा वाते न तुज्याः अभूवन् क्व तत् इन्द्रावरुणा इषाः वां येन स्मसिनं भरतः सखेभ्यः अयम् उङ्गिति वां पुरोत्तमः रयियं शश्वततमम् अवासे जोहवीति
स ज्योषौ इन्द्रावरुण मरुद्भिः दिवा पृथिव्या शृणुतं हवं मे अस्मे इति तत् इन्द्रावरुण वसु स्यात् अस्मे इति रइः मरुतः सर्ववीरः अस्मान् वरुत्रीः शरणैः अवन्तु अस्मान् होत्र भाराति दक्षिणाभिः बृहस्पते जुषस्व नः हव्यानि विश्वदेव्या रास्व रत्नानि दाशुषे शुचिम् अर्कैः बृहस्पतिम् अध्वरेषु नमस्यत अनामि ओजाः आचके वृषभं चर्षणीनां विश्वरूपम् अदाभ्यं बृहस्पतिं वरेण्यम् इयं ते पूषन् आघृणे स्तुतिः देवानव्यासि अस्माभिः तुभ्यं शस्यते तां जुषस्व गिरं मम वाजयन्ति अवाधियं वधूयुः इव योषाणां यः विश्वा अभि पश्याति भुवाना सं च पश्याति सः नः पूषा अविता भवत् तत् सवितुः वरेण्यं भर्गाः देवस्य धीमहि धियाः यः नः प्रचोदयात् देवस्य सवितुः भगं वाजयन्ताः पुरं ध्या भगस्य रातिम् ईमहे देवं नराः सवितारं विप्राः यज्ञैः सुवृत्तिभिः नमस्यन्ति धिया इषिताः सोमाः जिगाति गातुवित् देवानाम् एति निःकृतं ऋतस्य योनिम् आसदं सोमाः अस्मभ्यं द्विपदे चतुःपदे च पशवे अनमीवाः इषाः करत् अस्माकम् आयुः वर्धयम् अभिमातीः सहामानः सोमाः सधस्थम् असदत् आ नः मित्रावरुण घृतैः गव्योतिम् उक्षतं मध्वा रजांसि सुक्रतु इति सुक्रतु वृषंसा नमः पृथा मन्नः दक्षस्य राजसः द्राघिष्ठाभिः शुचे व्रता वृणाना जमत अग्निना योनो ऋतस्य सीदतं पातं सोमं वृथा त्वाभिः अग्ने सदं इत मन्यवाः देवासाः देवम् अरतिं निएरिरे इति कृत्वा निएरिरे अमर्त्यं यजता मर्त्येषु आ देवम् आ देवं जनता प्रचेतसं विश्वम् आ देवं जनता प्रचेतसं सः भ्रातारं वरुणम् अग्ने आवृत्स्व देवान् अच्छा सुमति यज्ञवानसं ज्येष्ठं यज्ञवानसं ऋतवानम् आदित्यं चर्षणे धृतं राजानं चर्षणे धृतं सखे सखायम् अभि आवृत्स्व आशुं न चक्रं वृथ्या इव रंह्या अस्मभ्यं दस्मा रंह्या अग्ने मृळेकं वरुणे स च विदः मरुद् स विश्वभानुषु तोकाय तुजे शुशुचा न शं कृधि अस्मभ्यं दस्मा शं कृधि त्वं नः अग्ने वरुणस्य विद्वान् देवस्य हेळाः अव यासज्येष्ठाः यज्येष्ठः वह्ने तमः शोषोचानः विश्वा द्वेषांसि प्रमुग्धि अस्मत् सः त्वं नः अग्ने आवामः भव ऊती नेदिष्ठा अस्याः उषसाः उष्टौ अव यक्ष्व नः वरुणं राणः वीहि मृळीकं हवः नः एति अस्य श्रेष्ठा भगस्य समुद्रक देवस्य चित्रतामा मर्त्येषु शुचि घृतं न तप्तम् अग्न्यायाः स्पारः देवस्य महना इव धेनोः त्रिः स्याता परमा सन्ति सत्या स्पारः देवस्य जनेमानि अग्नेः अनन्ते अन्तरिते परिवीतः आगात् शुचिः शुक्रः अर्घः रोरोचानः सः दूतः विश्वा इत अभिवष्टि सद्म होता हिरण्यरथः रं सो जिह्वः रोहित अश्वः पपुष्याः विभावा सदा रण्डः पितुमती इव संसत् सः चेतयत् मनुषः यज्ञबन्धुः प्रतं मह्या रशनया नयन्ति सः क्षेति अस्य दुर्यासु साधन् देवः मर्तस्य सधने त्वम् आप सः तु नः अग्निः नयतो जानन् अच्छा रत्नं देवभक्तं निविष्ट देवभक्तं यत् यविष्ठ देवभक्तं यत् अस्य धिया यत् विश्वे अमृताः अकण्वन् द्यौः पिता जनिता सत्यम् उक्षं सः जागत प्रथमः पस्त्यासु महः बुध्ने रजासः अस्य योनो अपात शीर्षा गुहमानः अन्ता आयोजोवानः वृषभस्य नीले
प्रशर्धः आर्त प्रथमं विवन्या ऋतस्य योना वृषभस्य नीले स्पारहः युवा वपुष्याः विभावा सप्त प्रगासाः अजनगन्त वृष्णे अस्माकम् अत्र पितराः मनुष्याः अभिप्रासेदुः ऋतम् आशुषाणाः अश्म प्रजाः दुघाः बव्रे अन्तः उत उस्राः आजन् उषसाः हुवानाः ते मरमृजत ददृवांसाः अद्रिं तत् येषाम् अन्ये अभिताः विवोचन् पश्व इन्द्रासः अभिकारम् अर्चन् विदन्त ज्योतिः चक्रवन्त धीभिः ते गव्यता मनसा दृग्धम् उग्धं गाः ये मानं परे सन्तम् अद्रिं दृढं नरः वचासा दैव्येन व्रजं गोमन्तम् उषजाः विबभ्रुरिते बभ्रुः ते मन्वता प्रथमं नाम धेनोः त्रिः सप्त मातुः परमाणि विन्दन् तत् जानतीः अभि अनुषत व्राः आभिः भवत् अरुणीः यशसा गोः नेशात् तमाः दुधीतं रोचता द्यौः उत देव्याः उषसाः भानुः अर्ता आ सूर्यः बृहतः तिष्ठत् अज्रान् ऋजुमर्त्येषु वृजिना च पश्यन् आत् इत पश्चात् बुधानाः वि अख्यन् आत् इत रत्नं धारयन्त भक्तं विश्वे विश्वासु दुर्यासु देवाः मित्राधिके वरुणा सत्यम् अस्तु अच्छा वोचेग शुशुचानम् अग्निं होतारं विश्वभारसं यजिष्ठं शुचि ऊधाः अतृणत् न गवाम् अन्धाः न भूतं परिसिक्तम् अंशोः विश्वेषाम् अदितिः यज्ञानां विश्वेषाम् अतिथिः मानुषाणाम् अग्निः देवानाम् अवाः वृणानः मलिकः भवतु जातवेदाः यः मर्त्येषु अमृताः ऋतवा देवः देवेषु अरतिः धाजि होता यजिष्ठः मन्नः शुचिद्धिः हव्यैः अग्निः मनुषः ईरिगिद्धिः इह त्वं सूनो इति सहसः नः अद्य जातः जातान् उभयगासः अन्तः अग्ने दूतः ईयसे सहसः नः अद्य जातः जातान् उभयगासः भयान अन्तः अग्ने दूतः ईयसे युजानः ऋष्वार्जुष्कान् वृषाणः शुक्रान् च अत्या वृधस्नु इति वृधस्नु रोहिता घृतस्नु इति घृतस्नु रथस्य मन्ये मनसा जविष्ठा अन्तः ईयसे अरुषा युजानः युष्मान् च देवान् विशाः आ च मर्तान् अर्यवणं वरुणं मित्रं येषाम् इन्द्रा विष्णु इति मरुताः अश्विनः उत अश्वाः अग्ने सुरथाः सुराधाः आ इत उङ्गिते वहास् हविषे जनाय गोमान् अग्ने अविमान् अश्वी यज्ञः द्रवत्साखा सदम् इत प्रमृष्यः इळावान् एषः असुर प्रजावान् दीर्घः रयिः बुध्नः सभावान् यः ते इध्वं जभरात् सस्विदानः मूर्धानं वा ततवाते त्वाया भुवः तस्य स्वतावान् वायुः अग्ने विश्वस्मात् सीम् अघ इतः उरुष्य यः ते भरात् अन्यते चित् अन्नं निशेषात् मन्द्रम् अतिथिम् उत ईरात् आ देवयुः इनधाते द्रोणे तस्मिन् रयिः ध्रुवः अस्तु दास्वान् यः त्वा दोषा यः उषसात् मृगं वा त्वा कृणवाते हविष्मान् अश्वाः न स्वे दमे आहेम्यावान् तम् अम्हासः पीपरः दाश्वांसं यः तुभ्यम् अग्ने अमृताय दाशात् दुवः ते स्रुक् न सह राजा शशमानः वियोषत् न येनम् अम्हाः परिवरत् अघयोः यस्य त्वम् अग्ने अध्वरं जुजोषः देवः मर्तस्य सुधीतं राणः प्रीता इत असत् होत्रा सा यविष्ठा असाम यस्य विधतः वृधासाः चित्तिम् अचित्तिं चिनवत् विद्वान् पृष्ठा इव वीता वृजिना च मर्तान्
राजे च नः अपत्याय देवा दितिं च रास्व अदितिं उरुष्य कविं शशासुः कवयाः अदब्धाः धारयन्तः दुर्यासु आयोः अतः त्वं दृश्यान् अग्ने एतान् पटभिः पश्येः अद्भुतान् अर्घ्यः एव इह त्वम् अग्ने वाघते स्वप्रणीतिः सुत सोमाय विधते यविष्ठ रत्नं भर शशमानाय घृष्वे पृथु चन्द्रम् अवासे चर्षणे प्राह अधः यत् भजम् अग्ने त्वाया पटभिः पश्येभिः चक्रमा तनूभिः रसं न कृन्तः भजम् अग्ने त्वाया पटभिः हस्तेभिः चक्रमा तनूभिः रथं न कृन्तः अपासा भुरिजोः ऋतं ये महोऽसोऽध्यः आशशाणाः अध मातुः उषसः सप्त विप्राः जायेमहि प्रथमाः वेधसः नृन् दिवः पुत्राः अङ्गीरसः भवेम अद्रिं वृजेम धनिनं शुचिन्ताः अध यथा नः पितरः परासः प्रत्नासः अग्ने ऋतम् आशशाणाः शुचि इत अयन् दीधीतिम् उक्षसाः क्षामा भिन्दन्तः अरुणीः अपाब्रह्म सुक्रमाणः उचः देवन्ताः अयः न देवाः जनीमा धमन्तः क्षन्तः अग्निं वृधन्तः इन्द्रम् ऊर्वं गव्यं परिसदन्तः अग्मन् आयुथा इव क्षुपति पश्वः अख्यत देवानां यत् जनीमा अन्ते उग्र मृतानां चित् उर्वशीः अकृप्रन् वृधे चित् अर्यः उपारस्य आयोः अकर्म ते अपासः अभूमा ऋतम् अवस्रं उषसाः भातीः नूनम् अग्निं पुरुधा चन्द्रं देवस्य मृमृजतः चारु चक्षुः अवोचाम कवये ताजुषस्व उत शोचस्व कृणुहि वस्यासः नः महाः राजः पुरवार प्रागन्धि आवह राजारम् अध्वरस्य रुद्रं होतारं सत्यजं रोदस्योः अग्निं पुरातनगित्नोः अचित्तात् हिरण्यरूपम् अवासे कृणुद्धम् अयं योनिः चक्रमा इयं वयं ते अर्वाचीनः परिवीतः निसीद इमाः उङ्गिते ते सो अपाका प्रतीचीः शृण्वते अद्रपिताय मन्मा चक्षासे मृळिकाय वेदः देवाय शस्तिम् अमृताय शंसा ग्रावा इव सोता मधुसुत यम् ईळे त्वं चित् नः शम्मी अग्ने अस्याः ऋतस्य बोधि ऋतचित् आधीः कदा ते उत्सासधमाद्यानि कदा भवन्ति सख्या गृहे ते कथा तत् वरुणाय त्वम् अग्ने कथा दिवे गृहसे कत् नः आगाः कथा मित्राय मीळुषे पृथिव्यै ब्रवाः कत् अर्यम्णे कत् भगाय कत् धिष्ण्यासु वृधसानः अग्ने कत् वाताय प्रतावसे शुभं ये परिज्मने न सत्याय अक्षे ब्रवाः कत् अग्ने रुद्राय नृघ्ने कथा महे पुष्टिं भराय पूष्णे कत् रुद्राय सुमाखाय हवेः दे कत् विष्णावे उर्गायाय रेताः ब्रवाः कत् अग्ने शरावे पूष्णे कत् रुद्राय सुमाखाय हवेः दे कत् विष्णावे उर्गायाय रेताः ब्रवाः कत् अग्ने शरावे बृहत्यै कथा श्रद्धाय मरुतां मृताय कथा सूरे बृहते पृच्छ्यमानः प्रति ब्रवः अदीतगे तुरागा साधा दिवः जाता वेदः चिकित्वान् ऋतेन ऋतं नियातम् ईळे आगोः आमास च आमुत पक्वम् अग्ने कृष्णा सती ऋषाता धासिना एषा जामर्गेण पयासा पीपाय ऋतेन हि स्म वृषभः चित् अक्तः पुमान् अग्निः पगासा पृष्ठ्येन अस्पन्दमानः अचरत् पिकः धाः वृषा शुक्रं दुदुहे पुष्णीः ऊधाः ऋतेन अद्रिं वि असन् ऋतेन अद्रिं वि असन् भिदन्ताः सम् अङ्गीरसः नवन्ता गोभिः शृणुं नरः परि सदम् उषसम् आविः स्वाहा अभवत् जाते अग्नौ ऋतेन देवीः अमृताः अमृताः अर्णाभिः आपाः मधुमतिभिः अग्ने वाजी न सर्गेषु प्रस्तुभानः प्रसदम् इत स्रवितवे दधन्युः
मा कस्य यक्षं सदं वित् हुरः गाः मा वेषस्य प्रमिनतः मा आपेः मा भ्रातुः अग्ने अन्द्रजोः ऋणं वेः मा सख्युः दक्षं रिपोः भुजेम रक्षा नः अग्ने तव रक्षाणेभिः रक्षाणः सुमुख प्रीणानः परते स्फुरा विरुजा वीळु अम्हाः जहि रक्षाः मही चित प्रवृधानं येभिः भवास्मनाः अग्ने अर्कैः इमान् स्पृशा मन्मभिः शोरा वाजान् उत ब्रह्माणि अङ्गिरः जुषस्सा शं ते शस्तिः देववाता जरेता एता विश्वा विदुषे तुभ्यं वेदः नीसानि अग्ने ऋण्या वचांसि वचाना कवये काव्यानि अशंसृशं मतिभिः विप्राः उक्थैः कृणुष्व पाजाः प्रसीतिं न पृथ्वीं याहि राजा इव अमवान् इभेन त्रिष्वीम् अनु प्रसीतिं द्रोणानः अस्ता असि विद्या रक्षसाः तपिष्ठैः तव भ्रमासाः आशुया पतन्ति अनुस्पृश धृषता शोषोचानः तव अंशे अग्ने जुह्वा पतङ्गान् असंदितः विसृजा विश्वाक उल्काः प्रतिस्पृशः विसृजा तूर्णितमः भव पाजुः विषः अस्याः अदब्धः यः नः दूरे अघशंसः यः अन्ते अग्ने मागीः ते विचिः आदधर्षेत् उत अग्ने तिष्ठ प्रति आतनुष्व नि अमित्रान् ओषतात् तिग्मा हेते यः नः अरातिं संविधान चक्रे नीचा तं धक्षे अतसं न शुष्कम् ऊर्ध्वः भव प्रति विद्या अधि अस्मत् आविः कृणुष्व दैव्यानि अग्ने अवस्थिरा तनुहि यात् जोनां जामिम् अजामिं प्रमृणीः शत्रून् सः ते जानाते सुमतिं यभिष्ठा यः ईवाते ब्रह्माणे गातुम् ऐरात् विश्वानि अस्मै सुदिनानि रायः जुम्नानि अर्घ्यः विदुरः अभिद्यौत् सः इत अग्ने अस्तो सुभगः सुदानोः यः ता नित्येन हविषा यः उक्थैः पिप्रीषति स्वे आयुषि द्रोणे विश्वा इत अस्मै सुदिना सा असत् इष्टिः अर्चामि ते सुमतिं घोषे अर्वाक् सं ते पपाता जरताम् इयं गीः अश्वाः ताः रथाः मर्जिगेम अस्मै इति क्षित्राणि धारयेः अनोद्योन् इह ता भूरि आचरेत् उपात्मन् दोषापस्तः दीदिवांसम् अनोद्योन् क्रीडन्तः ताः मनसः सपेम अभिद्युम्ना तस्थिवांसः जनानां यः ताः अग्ने अश्वाः सुहिरण्यः यः ताः अश्वाः सुहिरण्यः अग्ने उपयाते वसुमता रथेन तस्य त्राता भवसि तस्य सखा यः ते आतिथ्यम् आनुषक जुजोषत् महः रुजामि बन्धुता वचाभिः तत् मा पितुः गोतामात् अनुयाय त्वं नः अस्य वचासः चिकिद्धि होताः यविष्ठ सुक्रतो इति सुक्रतो दमूनाः अस्वप्नजः तरुणाजः सुषेवाः अतन्द्रासः अवर्काः श्रामिष्ठाः ते पादवाः सद्रिगिञ्चः सद्य अग्ने तव नः पान्तु अमूरा त्वगा वगं धन्याः त्वा ऊताः तव प्रणीति श्यामा वाजान् उभा शंसा सूदगा सत्या ताते अनुष्ठिया कृणुहि अह्रयाण अयाते अग्ने संविधा विधेम प्रति स्तोमं शस्यमानं गृभाय दह अशसाः रक्षसाः पाहि अस्मान् द्रुहः निदः मित्र महः अवद्यात् वैश्वानराग मिळुषे हरिः ओम।